व्याख्या मुद्रां करशरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशविप्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। साम्प्रतं विपत्तिषेधे परम कार्यम इति सूत्रस्य व्याख्यानं महाभाष्यदृष्ट्या प्रचलति। पूर्वं विचारितः आसीत् यत्र गुणात् एकादेशः इति विचारः। तत्र भाष्यग्रन्थः अस्ति काद्रवेयो मन्त्रमपश्यत् गुणस्य प्राप्नोत्येकादेशस्य परत्वात् गुणः स्यात् एकादेशो भवति अंतरंगतः इति विचारः अत्र वर्तते। अत्र कद्रुशब्दः वर्तते। भवन्तः जानन्त्येव कद्रुशब्दः तत्र नागानां माता वर्तते। तस्मात् कद्रुशब्दात् स्त्रीत्वविवक्षायाम् अत्र एकं सूत्रं वर्तते संज्ञायाम् इति। तेन अत्र ऊङ् प्रत्ययः प्राप्नोति स्त्रीत्वविवक्षायाम्। तथैव स्त्रीत्वविवक्षायाम् ऊङ् विसति अत्र स्त्रीभ्यो ढक् इत्यस्य अनन्तरं यद् वर्तते द्व्यचः इति सूत्रं तेन ढक् प्रत्ययः भवति। अनुबन्धरूपे सत्य ढकारः अवशिष्यते। अत्र स्थितिः एवं वर्तते। अत्र ढकारे स्थाने आयनेनीय ढकारां प्रत्यादीनां इति सूत्रेण अत्र ढ इत्यस्य एयादेशे अत्र ढोलोप्यकद्रवा इत्यनेन प्राप्तस्य लोपस्य प्रतिषेधात् अत्र स्थिति वर्तते कद्रु ऊ एय इत्यवस्थायाम् अत्र द्वयोः सूत्रयोः प्राप्तिः वर्तते। एकं सूत्रं वर्तते और गुणः इत्यनेन कद्रुघटकस्य उकारस्य गुणस्य प्राप्तिर्वर्तते। अथ च अत्र कद्रुघटकः उकारः ऊ घटकः उकारः उभयम् आदाय अत्र अकस्वर्णे दीर्घस्य प्राप्तिः वर्तते। पूर्वं किं भवेत्? अत्र भाष्यकारः कथयति परत्वात् गुणस्य प्राप्तिः वर्तते, अंतरंगत्वात् तत्र एकादेशस्य प्राप्तिः वर्तते इति रीत्या अत्र अंतरंगस्य बलवत्वात् अत्र पूर्वम् एकादेशः भवति तदा कद्रु ए इति भवति, एय इति भवति। अनन्तरम् और गुणः इति गुणे कृते सति काद्रवेयः इति रूपं निष्पद्यते आदिवृद्धौ सत्याम्। एवम् अत्र विचारः वर्तते। अत्र प्रश्नः भवति अकृते एकादेशे अप्रत्यय इति निषेधात् प्रातिपदिकत्वाभावात् अत्र तद्धित प्रत्ययः एव न स्यात् यावत् तत्र एकादेशः न क्रियते। यदा एकादेशः भवति तर्हि अन्तवद्भावात् प्रतिपदिकत्वात् तद्धितोत्पत्तिर्भवति इत्यान् पूर्वसिद्धत्वात् प्रयोजनम् एतत् इत्याहुः इति कस्यचित् कथनं वर्तते।
केचित् इत्यादि। अत्र नागेशभट्टः कथयति, अत्र उच्यते अकृतेपि एकादेशे अकृतेपि नोङ् धातुः इति तत्र ढे परे ढे लोप्यकद्रवा इति निषेधात् अत्र ज्ञापकात् तद्धित् प्रत्ययः भविष्यति कथनं वर्तते। नागेशभट्टः कथयति एतस्मिन् विषये यत् कद्रुनागमाता यदा वर्तते तर्हि अत्र यदि काचन मानुषी तदा अवृद्धाभ्यः इत्यणि प्राप्ते तद्बाधः अत्र द्व्यचः इति सूत्रेण अत्र ऊङ् भवति। एकादेशात् पूर्वं द्व्यस्ताभावे अत्र स्त्रीभ्यो ढक् इत्यनेन ढक् प्रत्ययः भवितुमर्हति। फलतः यदा ढक् भवति ढक् सति प्रातिपदिकात् इत्यस्य असम्बन्धेन लिङ्गविशिष्टपरिभाषया अपि तत्र प्रातिपदिकत्वस्य आरोपः भवितुमर्हति, तद्धितं भवितुमर्हति। व्यापकपर्यन्तानुधावनम् उचितं न वर्तते इति चिन्त्यं कैयटकथनम् इति एतैः प्रतिपादितम्। अतएव एणेय इति ढक् सिद्धिः। अत्र ज्ञापकादपि नोङ् धातुः ढे लोप्यकत्वा इति निषेधात् ज्ञापकादपि तद्धित् प्रत्ययस्य कथनं तत्र उचितं नास्ति। अंतरंगम बलवत् इति ज्ञापनेनैव कृते एकादेशे अत्र एकादेशे कृते सति अत्र ढक् प्रत्ययः भवति, तेन तत्कार्यं भवितुमर्हति इति कथनस्य आशयः। तात्पर्यम् इत्थं वर्तते यत् अकृतेपि एकादेशे नोङ् धातोः इति ढे लोपे अकद्रवा इति निषेधज्ञापकात् अत्र तद्धित् प्रत्ययः। नागेशभट्टस्य कथनं वर्तते लिङ्गविशिष्टपरिभाषा यत्र सिद्धे ज्ञापकस्य तत्र आचरणम् उचितं नास्ति, किन्तु अत्र अंतरंगम बलवत् यथा भाष्यकारेण उक्तं परत्वात् गुणः प्राप्नोति एकादेशस्य प्राप्नोति अंतरंगत्वात् तत्र एकादेशः भवति, फलतः न कश्चन दोषः इति समाहितम्। अपरम् उदाहरणम् एतस्य वर्तते द्विवचनात् एकादेशः। अत्र ज्ञा इति शब्दः ओदनम् इति शब्दः। काचित् ज्ञा नाम धेया काचन स्त्री तत्र समासः भवति ज्ञा इति शब्देन ओदन शब्देन सह। ज्ञायाः ओदनः इति ग्यौदनः एवं रूपेण अत्र ग्यौदनः इति शब्दः निष्पद्यते। आत्मानं ग्यौदनम् इच्छति या ग्यौदनम् इच्छति इत्येव, आत्मानं नहीं, ग्यौदनम् इच्छति इति विग्रहे अत्र आत्मानं ग्यौदनम् इच्छति, आत्मानं ग्यौदनम् इच्छति इति विग्रहे ग्यौदन शब्दात् तत्र क्यच् प्रत्ययः भवति। क्यच् च इत्वादिकारे सति ग्यौदनीय इति शब्दः निष्पद्यते। तस्मात् तत्र सनाद्यन्ता धात्वरिधातुसंज्ञायां जातायां लट् तिवादिकार्ये सति ग्यौदनीयत् इति रूपं निष्पद्यते। यदा ग्यौदनीयुतम् इच्छति इति विग्रहः भवति तदा ग्यौदनीय इति क्ययन्तात् धातोः यदा सन् प्रत्ययः भवति तदा ग्यौदनीय स इत्यवस्थायाम् अत्र सन्नगो इति द्वित्वे तत्र ज्ञा इत्यस्य द्वित्वं स्यात्। प्रथमैकाचित् ग्यौ इति वर्तते, तो ग्यौ इति भवेत्। अत्र अभ्यासादिकार्ये सति ह्रस्वे सति एक तत्र हलादिशेषः इति कृत्वा अत्र जु ग्यौदनीय इति भवति। जु ग्यौदनीय स इति सनः अर्धातुकत्वादाचुरिदे डागमे अतुल इत्यत्र या घटकस्य कारस्य लोपे चुग्यौदनीय स इत्यत्र धातुसंज्ञायां जातायां
लटितिप् शिवादिकार्ये सति जुग्यौदनीयशति इति भवति। अत्र किं भवति? अत्र ज्ञा ओदन इत्यवस्थायां या ज्ञा ओदनीय इत्यवस्थायां सन प्रत्यये सति तत्र ज्ञा ओदनीय स इत्यवस्थायां एकादेशोऽपि प्राप्नोति वृद्धिरेच इत्यादिना वृद्धिरूपेकादेशः संज्ञको इति द्वित्वं प्राप्नोति। अत्र द्विवचनं नित्यं कृतेपि एकादेशे प्राप्नोति अकृतेपि इति कृत्वा अत्र नित्यत्वात् द्विवचनस्य प्राप्तिर्भवति। किन्तु एकादेशः अन्तरङ्गः भवति अन्तर्भूतनिमित्तकत्वात् एकादेशस्य ज्ञा औ इत्येव अंशः तत्र उद्देश्यं भवति। द्विवचनस्य च तत्र ज्ञा ओदनीय स इति सर्वमपि तस्य निमित्तं भवति इति कृत्वा अन्तर्भूतनिमित्तकत्वात् अत्र अन्तरङ्गत्वात् एकादेशः पूर्वं भवति। तेन ज्ञौदनीय इत्यवस्थायां द्वित्वादिकार्ये सति जुग्यौदनी ईशति एव रूपेण एतत् सर्वं निष्पद्यते। अग्रे तथैव अस्ति अल्लोपादेशः। अन्यत् तत्र उदाहरणं प्रस्तौति शुना शुने इति। तत्र श्वन शब्द तत्र श्वन शब्दात् अत्र ट प्रत्ययः अथवा ङे प्रत्ययः क्रियते। श्वन ङे श्वन ट इति स्थितिर्भवति। अत्र श्वयुमगो नाम तद्धिते इति सूत्रेण संप्रसारणं भवति। संप्रसारणे सति किं स्वरूपं भवति? शा उ अन् ट आ अथवा ए इति भवति। अत्र संप्रसारणाच्च इति एकादेशस्य प्राप्तिर्भवति। एवमेव अत्र भसंज्ञायां जातायाम् अल्लोपो न इति सूत्रेण अनघटकस्य अकारस्य लोपस्य च प्राप्तिर्वर्तते। तत्र किं स्यात्? लोपो वा स्यात् एकादेशो वा स्यात् इत्यवस्थायां भाष्यकारः कथयति परत्वात् लोपस्य प्राप्तिः वर्तते। किन्तु अन्तरङ्गत्वात् अत्र एकादेशः सम्प्रसारणात् चेत् पूर्वोपः पूर्वं भवति। तेन शुन इति रूपं निष्पद्यते। तस्य प्रवृत्त्यनन्तरम् अनः घटकस्य अकारस्य अभावात् अत्र अल्लोपो न सूत्रस्य प्रवृत्तिः न भवति। तेन शुना शुने इति रूपं निष्पद्यते इति एतस्य तात्पर्यम्। एतस्मिन् विषये कैयटः किञ्चित् शङ्कते। सः कथयति ननु श्वयु इति सम्प्रसारणे कृते तस्य असिद्धवदत्राभावात् इति न असिद्धत्वात् न संयोगात् भमन्तात् इति निषेधात् अत्र अल्लोपस्य प्राप्तिरेव नास्ति। कथं पुनः अत्र अयं भूतः विचारः कृतः यत् परत्वात् अल्लोपः एकादेशो भवति अन्तरङ्गतः इति प्रश्नः कथं समागतः इति अयं प्रश्नः उत्थापितः। एतस्य उत्तरं स एव ददाति। एवं तर्हि प्राग्भात् इत्यसिद्धत्वम् आश्रित्य अत्र सिद्धवत्रात् इत्यस्य प्राग्भात् इत्यसिद्धत्वम् आश्रित्य अत्र एतस्य एवं भूतस्य प्रवृत्तिर्भवति इति तात्पर्यं कथितवान् कैयटः। तद्दृष्ट्या अत्र सिद्धवात् असिद्धवदत्राभावात् यस्य प्रवृत्तिरेव न भवति। अतः उक्तम् एवं तर्हि प्राग्भात् इति असिद्धत्वम् आश्रित्य एतत् उक्तम्। अर्थात् असिद्धवत्प्राभात् इति सूत्रस्य तत्र असिद्धत्वं वर्तते सूत्रं तत्र न प्रवर्तते। तथा विचार्य अत्र भाष्यकारस्य कथनं वर्तते।
नागेशभट्टः कथयति तस्य स्नसोरल्लोपः इत्यप्रकरणेन अनित्यत्वात् अनाश्रयणम् इति वक्तुं युक्तम्। अर्थात् अत्र स्नसोरल्लोपः इति सूत्रे यत् तपरकरणं वर्तते, अल्लोपः इत्यत्र अथलोपः अल्लोपः इत्यत्र तपरकरणं वर्तते, तो तपरकरणेन अत्र असिद्धवत्राभावात् इति यत् सूत्रं वर्तते तत् अनित्यं भवति। तादृश अनित्यत्वम् आदाय तस्य अप्रवृत्तिः। वारणादाङ्गं बलीयः इत्यनित्यत्वात् इत्यपि अनित्यत्वात् नाश्रितम्। वारणादाङ्गं बलीयः इत्यस्यापि प्रवृत्तिः यत्र न भवति, कथं तस्यापि अनित्यत्वात्। प्रश्नः भवति न च अन्तरङ्गपरिभाषायापि अभियत्वेन दृष्टा बहिरङ्गस्य सिद्धतया सर्वथा न इदम् उदाहरणम् इति वाच्यम्। यतो हि अन्तरङ्गपरिभाषा अपि आभियत्वं वर्तते, तद्दृष्टा बहिरङ्गस्य सिद्धतया इदं कार्यं स्वयमेव न स्यात्, इदम् उदाहरणमपि न भवितुमर्हति इति कस्यचित् शङ्का वर्तते। तस्मिन् विषये भाष्यकारः तत्र नागेशभट्टः समादयति, वाह ऊठ सूत्र ज्ञापिता सिद्ध परिभाषया आभियत्वेपि अंतरंगं बलीयः इत्यस्यास्तत्वे मानाभावात्। तत्र वाह ऊठ इति सूत्रेण ज्ञापिता या अंतरंग परिभाषा तस्य आभियत्वेपि सापि परिभाषापि आभियता वर्तते। आभियत्वेपि अंतरंगं बलीयः इत्यस्याः तत्वे, अर्थात अभी अंतरंगम बलीयः इति काचन भिन्ना परिभाषा वर्तते इति कस्यचित् यत् कृतं वर्तते, तर्हि तस्य अस्तित्वे मानाभावः अर्थात् तादृशा परिभाषा काचन नास्ति। धर्मिग्राहकमानेन तां प्रति बहिरङ्गस्य अभियत्वा सिद्धत्वा प्रवर्तनाच्च। तो धर्मिग्राहकमानेन तां प्रति अर्थात् बहिरंग परिभाषां प्रति बहिरंगस्य आभीय असिद्धत्व अप्रवर्तनात्, अर्थात् अत्र अंतरंगं तत्र सिद्धं बहिरंगम् अंतरंगे इति परिभाषायाः अत्र विषये अत्र आभीय इति परिभाषा न प्रवर्तते इत्येव परिकल्पनीयम्। इत्थम् अत्र समाहितम्। अत्रोच्यते भाष्यकारः एव एतस्य प्रयोजनस्य विषये चिन्तयति, नैतदस्ति प्रयोजनम्, एतत् प्रयोजनं न भवितुमर्हति। कथं नास्ति अत्र विशेषतः अल्लोपेन वा निवृत्तौ सत्यां पूर्वत्वेन वा। अत्र भवान् यथा कथयति अत्र परत्वात् अल्लोपः प्राप्नोति, एकादेशः भवति अन्तरङ्गतः, किन्तु एतत् प्रयोजनं न भवितुमर्हति। नास्ति अत्र विशेषः अल्लोपेन वा निवृत्तौ सत्यां पूर्वत्वेन वा, अर्थात् शुनः शुने इति रूपस्य विषये यत् चिन्तनं वर्तते चेत् अल्लोपः पूर्वं भवति, तत्रापि शुने शुना इति रूपमेव स्यात्। अल्लोपश्चेन्न भवति परत्वात् अन्तरङ्गत्वात् अत्र तं प्रबाध्य अल्लोपम् अत्र पूर्वरूप एकादेशः प्रवर्तते, तदापि न काचित् हानि, तत्रापि शुनः शुनैत्येव रूपं निष्पद्यते। अल्लोपेन वा निवृत्तौ सत्यां पूर्वत्वेन वा, अत्र न काचित् हानिः रूपसिद्धौ। फलतः एतत् उदाहरणं न भवितुमर्हति एतस्य प्रयोजनत्वेन इति कश्चन एतत् प्रयोजनं निराकृतवान्। भाष्यकारः कथयति, अयमस्ति विशेषः अल्लोपेन निवृत्तौ सत्याम् उदात्त निवृत्तिस्वरः प्रसज्येत। कारणं किमस्ति? श्वन इति शब्दः उदात्तः वर्तते। यदा अत्र अकारस्य लोपस्य निवृत्तिः स्यात् तदा अत्र उदात्त निवृत्तिस्वरः अत्र प्रसज्येत। अनुदात्तस्य यत्रोदात्तलोपः इति सूत्रेण अत्र
तत्र उदात्त निवृत्तिस्वरः प्राप्ति स्यात्। यदा तत्र लोपः न भवति तदा एतत् सूत्रं न प्रवर्तते। अत्र भाष्यकारः पुनः अपि एतस्मिन् विषये कथयति, नात्रोदात्त निवृत्तिस्वरः प्राप्नोति। अत्र उदात्त निवृत्तिस्वरस्य प्राप्तिः न भवितुमर्हति। किं कारणं? नगोष्वन साववर्ण इत्यादि सूत्रेण उदात्त निवृत्तिस्वरस्य अत्र प्रतिषेधः भवति। गवादिभ्यः परस्य उदात्तत्वं न इति कथयति। अत्र षण् इति शब्दः तत्रैव वर्तते, अतः अत्र उदात्त निवृत्तिस्वरः न वर्तते, न भवितुमर्हति प्रतिषेधः। पुनः तेषां विषये भाष्यकारः कथयति, नैष उदात्त निवृत्तिस्वरस्य प्रतिषेधः। अत्र उदात्त निवृत्तिस्वरस्य प्रतिषेधः नास्ति। कस्य तर्हि? तृतीयादिस्वरस्य प्रतिषेधः भवति। यत्र तर्हि तृतीयादिस्वरो नास्ति शुनः पश्य। अत्र तृतीयादिस्वरः इत्यस्य किं तात्पर्यं? तृतीया विभक्तेः स्वरः इत्यस्य तात्पर्यं वर्तते। तृतीयादिविभक्तिस्वरः। अत्र नैष उदात्त निवृत्तिस्वरस्य प्रतिषेधः। कस्य तर्हि? तृतीयादिस्वरस्य प्रतिषेधः। यत्र तर्हि तृतीयादिस्वरो नास्ति शुनः पश्य। यहाँ तृतीयादिस्वरः न भवितुमर्हति इत्यर्थः। एतस्य तात्पर्यं वर्तते। अत्र तृतीयादि विभक्तिस्वरस्य विधायकं सूत्रं किमस्ति? तो अत्र सूत्रं वर्तते सावेकाचस्तृतीयादिर्विभक्तिः इति सूत्रं वर्तते। एकास्त्वात् अत्र तृतीयादिर्विभक्तिरुदात्ता भवति इति एतस्य तात्पर्यं वर्तते। अत्र उदात्त निवृत्तिस्वरस्य प्रतिषेधः स्यात्। नैष उदात्त निवृत्तिस्वरस्य प्रतिषेधः कस्य तर्हि? तृतीयादिस्वरस्य प्रतिषेधः। ये तर्हि तृतीयादिस्वरो नास्ति शुनः पश्य। तृतीयादिस्वरः तत्र शुनः पश्य अत्र न स्यात्। शुनः पश्य तो शुनः इति द्वितीयान्तं पदम्। अत्र दोषानुभवति। अत्र शुना शुने इत्यत्र तु तृतीयादिस्वरस्य भवति। शुनः पश्य अत्र यदि तृतीयादिर्विभक्ति यदि तर्हि तृतीयादिस्वरो नास्ति शुनः पश्यति। शुनः अत्र द्वितीयान्तं पदम्, अतः तत्र निषेधस्य प्राप्तिरेव नास्ति, तत्र दोषः भवितुमर्हति। एवं रूपेण प्रतिपादितम्। अत्र कथनमस्ति, प्रदीपकारस्य शुनः पश्य इत्यत्र अत्र हि नगोष्वान् इति प्रतिषेधाभावात् अल्लोपे सति उदात्त निवृत्तिस्वरप्रसंगः अत्र भवितुमर्हति। तस्मात् पूर्वम् एकदेशः इति कथनीयम्, अनन्तरं तत्र कार्यं भवति, अर्थात् अत्र दोषः वर्तते। यतो हि सावेकास्तृतीयादिर्विभक्तिरुदात्ता इत्यत्र केवलं तत्र टादिषु विभक्ति विषये तादृशं स्यात्, किन्तु षस् विभक्ति विषये न भवति। एवञ्च सति अल्लोपि उदात्त निवृत्तिस्वरः अत्र प्रयोजनवशात् अत्र वर्तते, फलतः अत्र सः दोषः भवति इति कथितं कथनं वर्तते भाष्यकारस्य। एवं तर्हि न लाक्षणिकस्य प्रतिषेधं शिष्मः किं तर्हि येन केनचित् प्राप्तस्य विभक्तिस्वरस्य प्रतिषेधः। अत्र प्रयोजनस्य निराकरण विषये पुनः अपि कथयति। एवं तर्हि लाक्षणिकस्य प्रतिषेधं शिष्मः, अर्थात् तृतीयादि शब्द विशेषम् उपादाय विहितस्य प्रतिषेधं कथयामः। येन केनचित् प्राप्तस्य विभक्तिस्वरस्य प्रतिषेधः विषये तत्र नास्ति। किं तर्हि येन केनचित् प्राप्त विभक्तिस्वरस्य प्रतिषेधः। तो अत्र तृतीयादि विभक्ति सावेकास् तृतीयादि विभक्तिर् इत्यादि विषये अत्र न अनुवर्तते व्यक्तिरित्येव। एवं शुनः इत्यादौ अपि नास्ति फलभेदः। अत्र फलभेदः न भवितुमर्हति। तात्पर्यं किमस्ति? अत्र कथनम् इत्थं वर्तते, तत्र यत्र तृतीयादि शब्द विशेषम् उपादाय विधानं वर्तते तस्य प्रतिषेध विषये कथनं नास्ति। अत्र सावेकाचस्तृतीयादि विभक्ति निष्प्रतिषेधस्य विषये तत्र कथनं नास्ति। किं तर्हि येन केनचित् प्राप्तस्य विभक्तिस्वरस्य प्रतिषेधः। येन केनचित् प्राप्तस्य विभक्तिस्वरस्य प्रतिषेधः कः भवति?
अत्र स एव यत्र तत्र अनुदात्तस्य यत्रोदात्तलोपः इति सूत्रेण प्राप्तं यः स्वरं तस्य बाधनाय एतत् प्रयोजनम् अत्र दत्तं वर्तते। यदि तर्हि व्यक्तिर्नास्ति बहुशुनि इत्यत्र, तो बहुशुनि बहोर्नय वदुत्तरपदभूम्नि इत्यन्तो दात्तत्वं तस्माद् कृते अल्लोपे क्रियमाणे अत्र उदात्तनिवृत्तिस्वरः स्यात्। अत्र कथं भवितुमर्हति? अत्र तु एतदर्थम् अत्र प्रयोजनम् अङ्गीकरणीयम् उच्यते। यदि पुनः अयम् उदात्तनिवृत्तिस्वरस्य प्रतिषेधः विज्ञायते, यदि इत्थं स्यात् यदि उदात्तनिवृत्तिस्वरस्य प्रतिषेधं कथयेत् तर्हि किं स्यात्? तत्र नैवं शक्यम्। इह प्रसज्येत कुमारी इति, अत्र कुमारी विषये प्रसज्येत कुमारशब्दः तत्र सुव्यक्तिपरे अवर्णान्तः वर्तते। गीपिषति अत्र उदात्तस्वरो न भवति। अतः अत्र एतस्यापि तत्र प्रसक्तिः स्यात्। उच्यते एवं तर्हि आचार्यप्रवृत्तिर्ज्ञापयति नोदात्तनिवृत्तिस्वरः शुनि अवतरति, अर्थात् उदात्तनिवृत्तिस्वरः शुनि इत्यत्र न भवति। यदयं स्वनशब्दं गौरादिषु पठति अन्तोदात्तार्थं यत्नं करोति, सिद्धं हि स्यात् गीपैव, तत्र गीपम् इति विधायैव तत्र तथा भवितुमर्हति। शुनि इति रूपं भवति। तो स्वन शब्द गौरादिषु अन्तोदात्तार्थं पठति, तो स्वन शब्द गौरादिषु अन्तोदात्तं पठति चेत् अन्तोदात्तं भवति। तो तत्र सा अन्तोदात्तता अत्र गीप् प्रत्ययं विधाय भवितुमर्हति। किमर्थं? तादृशं प्रयोजनं वर्तते। एतस्मिन् विषये प्रदीपकारः सम्यक् व्याख्याति यत्र शुनि इत्यत्र गीपः उदात्तनिवृत्तिस्वरसिद्धत्वात् किं गीष विधानेन इत्यर्थः। तदेवं अल्लोपात् एकादेश स्वरार्थत्वं दूषितं प्रयोजनान्तरं तु अस्त्येव इति प्रतिपादितं कैयटेन। अर्थात् यत्र अल्लोपः भवति तदा अन उपधालोपिन इति सूत्रेण अत्र गीष्यति बहुशुनि इति रूपः भवति। यदा तु एकदेशेन अल्लोपः बाध्यते तदा उपधालोपित्वाभावात् अत्र ङीप् प्रत्ययस्य अभावात् बहुश्चेति, अर्थात् गौरादि तत्र बहुश्चेति बहुशित्यादि आदाय अत्र ङीष प्रत्ययः भवति। षित् गौरादिभ्यः षित् सूत्रेण अत्र ङीष न भवितुमर्हति। कथम्? अनुत्सर्जनात् इत्यस्य अधिकारात्। भाष्ये तु बहुशुनि इति प्रत्याख्यानवादी मतेन एतस्य कथनं वर्तते। तत्पक्षे किल ङीपाभाव्य अर्थात् ङीप् प्रत्ययः तत्र भवति। न्यायमूलं च अन्तरङ्गं बलीयः इति, एतत् न्यायमूलं वर्तते। न च न्यायस्य अत्र केनचित् बाधः अस्ति। बहुष्वा इत्येव भाव्य, अत्र बहुष्वा इत्येव भवति, बहुशुनि इति न भवति इति कस्यचित् कथनं वर्तते। एतस्मिन् विषये अत्र न्यायविद इत्याहुः इति पक्षमादाय नागेशभट्टः कथयति भाष्यस्य उदात्तनिवृत्तिस्वरकृतवैलक्षण्य परिहारमात्र तात्पर्यगतया न न्यायबाधकत्वम्। भाष्यग्रन्थः यः वर्तते सः उदात्तनिवृत्तिस्वरकृतस्वरवैलक्षण्य परिहारः एव तस्य तात्पर्यं वर्तते, तथा न्यायस्य बाधा न भवति। डाबुभ्याम् इति सूत्रस्य भाष्यरीत्या बहुष्वा इत्येव भाष्यसम्मतं वर्तते। अर्थात् बहुष्वा इत्येव कथनीयं, बहुशुनि इति आवश्यकता एतस्य शब्दस्य नास्ति। अल्लोपे न च अल्लोपे इत्यस्य स्थानित्वात् यण् स्यात्। कुतो नापादितः? अत्र यण् कथं नापादितः वर्तते? उच्यते यूनस्ति शुनः पुच्छ इत्यादि निर्देश वारण संभवात्। वस्तुतः लोपे सर्वानुदात्तं शुना इति प्राप्नोति पूर्वरूपित एकदेश स्वरेण आदिदात्तत्वम् इति विशेषः। नागेशभट्टः कथयति शुना इत्यत्र सर्वानुदात्तत्वं प्राप्नोति अत्र अकारस्य लोपे।
पूर्वरूपे तु एकादेश स्वरेण आद्युदात्तता प्राप्नोति इति धिया अत्र एकादेशः अनन्तरं तत्र कृतं वर्तते इति एतस्य तात्पर्यं भगवता भाष्यकारेण प्रतिपादितम्। अग्रे तावत् अतः शुना शुने इति उदाहरणं भवितुमर्हति। एवं रीत्या शुना शुने इत्यस्य उदाहरणत्वस्य पूर्वं विधानम् अनन्तरं खण्डनम् अनन्तरं पुनः उपपादनम् इति एवं भूतः विचारः अत्र सञ्जातः। अधुना अपरः विचारः भवति स्वरादेकादेशः। स्वरस्य विधानम् एकादेशस्य विधानं यथा सौथति वैक्षमाणि अत्र वर्तते। अत्र किं भवति सु उत्थिति इति वि ईक्षमाणि इति स्वरूपं वर्तते। तो सुत्थिति इति शब्दः वर्तते, वीक्षमाणि इति शब्दः वर्तते। तत्र अत्र इय प्रत्ययः। तेन अत्र सु उत्थित इ वि ईक्षमाण इ इत्यवस्था वर्तते। अत्र किमस्ति, अत्र स्वरस्य प्राप्तिः वर्तते। यतो हि सु उत्थित इ वि ईक्षमाण इत्यवस्थायाम् अत्र सु घटकस्य उकारस्य वि घटकस्य उकारस्य अत्र उदात्तत्वात् स्वरिते वानुदात्ते पदादौ इत्यनेन पक्षस्वरितस्य प्राप्तिर्भवति। एकादेशस्य च प्राप्तिर्भवति। पूर्णरूपस्य एकादेशस्य उभयत्र तत्र दीर्घरूपस्य एकादेशस्य अत्र प्रवृत्तिर्भवति। सु उत्थित इत्यत्र वि ईक्षमाण इत्यत्र किं स्यात्, अन्तरङ्गत्वात् तत्स्वरस्य प्राप्तिर्भवति, किन्तु परत्वात् स्वरस्य प्राप्तिर्भवति। स्वरं प्रवाद्य अन्तरत्वात् तत्र एकादेशः भवति। एकादेशे सति कृति तत्र सर्वकार्ये विधाने सति वृद्ध्यादिकार्ये सति सौतिथिः वैक्षमाणि इति रूपं निष्पद्यते। एवं विचारः तत्र समागतः। एतस्मिन् विषये किमपि अन्यत् कथनं नास्ति। अत्र स्वरस्य प्राप्तिः या कथिता वर्तते सा अत्र इय प्रत्ययवदाय इनित्यादिर्नित्यम् इति सूत्रेण आद्युदात्ततायाः प्राप्तिर्भवति इति तात्पर्यं वर्तते। गुणस्य च इत्तोत्वयोश्च नास्ति सम्प्रधारणा। तो गुणस्य अत्र इकारस्य उकारस्य गुणः स्यात् कदाचित्। अत्र इत्वस्य उत्वस्य गुणस्य अत्र प्राप्तिर्नास्ति, परत्वात् गुणेन न भाव्यो, अर्थात् तत् गुणस्य प्राप्तिर्न भवति। अत्र एकम् उदाहरणं वर्तते। अपरम् उदाहरणं वर्तते वृद्धेरित्वत्वे इति उदाहरणं। स्तैरणी पौर्तिः। अत्र स्तीर्णि इति शब्दः वर्तते, पूर्तिः इति शब्दः वर्तते। नहीं, एवं तत्र स्तीर्ण इति शब्दः पूर्त इति शब्दः वर्तते। स्तीर्णस्य अपत्यम या पूर्तस्य अपत्यम इत्यादि अर्थे अत्र किं भवति, अत्र वृद्धि प्राप्ता भवति। तते शचमादेः सूत्रेण तत्र वृद्धि प्राप्नोति। अत्र स्त्री घटकस्य ऋकारस्य अत्र गुणस्य प्राप्तिर्भवति। परत्वात् तो इत्वस्य उत्वस्य च प्राप्तिर्भवति। तो पूर्वम् इत्वम् उत्वं वा स्यात्, वृद्धिर्वा स्यात्, तो परत्वात् वृद्धि प्राप्नोति। इत्वत्वे भवतः अंतरंगत्वात्, अर्थात् स्त्री इति धातु प्री इति धातु वर्तते। स्त्री इति धातु, प्री इति धातु,
तस्मात् क्त प्रत्ययः स्त्रीता प्रीता इति भवति। अत्रैव तत्र इय प्रत्ययः अपि भवति। अत्र आदिवृद्धिरपि प्राप्नोति, अथ च अत्र ईत्वस्य उत्वस्य च प्राप्तिः भवति। रीघटकस्य तत्र ऋकारस्य स्थाने ईत्वस्य प्राप्ति, प्री इत्यत्र ऋकारस्थाने ऊकारस्य प्राप्तिर्भवति। अत्र किं भवेत्? आदिवृद्धिर्वा स्यात्, ईत्वम् उत्वं वा स्यात् इति एवं रूपेण स्थिति अत्र भवति। तादृशः एव प्रसङ्गः अत्र वर्तते। किं वा स्यात् अत्र? भाष्यकारः कथयति परत्वात् वृद्धिः प्राप्नोति अत्र इत्युक्ते भवतः अंतरंगात्। तो अत्र परत्वात् आदिवृद्धेः प्राप्तिर्भवति, किन्तु आदिवृद्धिं प्रवाद्य अंतरंगत्वात् अत्र स्त्रीत इत्यत्र ईत्वं भवति, प्रीत इत्यत्र उत्वं भवति। वर्णप्रः इत्यनेन अपरेषते। तो स्तीर्ण पूर्त इति भवति। दीर्घे सति स्तीर्ण नहीं एवं तत्र अनन्तरम् आदिवृद्धौ सत्यां स्त्रैर्त अत्र नकारस्य तकारस्य नकारः पूर्वं भवति, तदाभ्यनुष्ठितः पूर्वस्य तदा इति सूत्रेण। अनन्तरं तत्र आदिवृद्धौ सत्यां तत्र संपूर्णे कार्ये सति तत्र प्रयोगः भवति स्थैर्णी पौर्तिः इति रूपं जायते। अत्र कथयामि तावत्। अत्र यह अत्र वर्तते प्रीत इत्यवस्थायां तत्र उदोष्ठपूर्वस्य इति सूत्रेण अत्र उत्तम भवति। एवं ऋत इत् धातोः इति सूत्रेण स्त्रीत इत्यत्र इत्वं भवति। वर्णप्रः इत्यनिरूपणं कथ्यते। तत्र स्तीर्त पूर्त इति भवति। अत्र स्तीर्त इत्यत्र तकारस्य नकारे कृते अत्वे स्तीर्ण इति भवति। अनन्तरं ये प्रत्यये सति आदिवृद्धौ सत्यां स्थैर्णी पौर्तिः इति रूपं जायते इति एतस्य तात्पर्यमस्ति।
अत्र विचारः पूर्वं सञ्जात एव, अत्र किमपि अत्र अन्यः विचारः नास्ति। अत्र केन सूत्रेण इत्थं भवति उत्तम भवति तदर्थम् एतत् चिन्तनम् अस्माकम् आसीत्। यत् ऋत धातोः स्थैर्णि इत्यत्र उदोश्च पूर्वस्य इति सूत्रेण अत्र पौर्तिः इत्यत्र उत्तम, अन्यत् सर्वकार्यं पूर्वदेव वर्तते। दुर्वचनादित्वोत्वे अत्रापि आते स्तीर्यते आपो पूर्यते एवं स्थिति अत्र वर्तते। अत्रापि स्त्री धातुः प्री धातुः वर्तते। अत्र कर्मणि लकारः यगागमः, अत्र ऋत धातुः इत्यनेन इत्त्वं, तत्रापि उदोषपूर्वे इत्यनेन उत्त्वम्। अत्र दुर्वचनस्यापि प्राप्तिर्भवति। अत्र अचोरहाभ्यां द्वे इति सूत्रेण अत्र द्वित्वस्य प्राप्तिर्भवति, इत्तस्य उत्तस्य च प्राप्तिर्भवति। तो दुर्वचनं प्राप्नोति, इत्युत्वे च प्राप्नोति। तो नित्यत्वात् दुर्वचनस्य प्राप्तिर्भवति, इत्युत्वे भवतः अन्तरङ्गात्, अत्र अन्तरङ्गत्वात् अत्र इत्युत्वे भवति। नयं तत्र अस्ति, क्षम्यतां, स्त्री धातु प्री इति धातु समात् तत्र यङ् भवति, स्त्री य प्री य इति भवति। अत्र इत्वस्य उत्वस्य च प्राप्तिर्भवति, सूत्रं तदेव यत् उक्तमासीत्। अथ च यङि च इति द्वित्वस्य प्राप्तिर्भवति। अत्र किं भवेत्? तो अत्र नित्यत्वात् अत्र दुर्वचनस्य प्राप्तिर्भवति, अन्तरङ्गत्वात् इत्वस्य उत्वस्य च प्राप्तिर्भवति। अत्र किं जायते? अत्र तत्र अन्तरङ्गत्वात् इत्वस्य उत्वस्य विधानं भवति इति एवं रूपेण तेन स्तीर्यते पूर्यते इति रूपं जायते। अत्र नागेशभट्टस्य कथनं वर्तते, अत्र एकाच्त्वानभ्यासत्व प्रथमत्वादि बहुपाध्यपेक्षत्वेन द्वित्वस्य बहिरंगत्वं बोध्यम्। इदं प्रयोजनम् एकदेशयुक्तिः द्वयोः नित्यत्वे अनित्यत्वे परत्वादि इत्यादि सिद्धेः। यगन्तस्य द्वित्वेन तस्य अपरनिमित्तकत्वेन अन्तरङ्गत्वात् इत्येन्ये अत्र अन्तर्गत्वात् तस्यैव वर्तते इत्यापि कश्चित् कथनं वर्तते। फलतः एतद् उदाहरणं दानं यत् उचितं नास्ति इति नागेशभट्टः अत्र एतद् भाष्यम् एकदेशी मन्यते इति एतस्य प्रतिपादनेन अत्र भवति एवं रूपेण। अत्र एवं तत्र विचारणीयमस्ति, यदा अत्र इ इत्यस्य स्थैर्य पूर्य इति वर्तते, यगन्तस्य अत्र द्वित्वस्यापि प्राप्तिरस्ति। तत्र द्वित्वं भवति वा न वा भवति, किं वा जायते, एतस्य विषयेपि चिन्तनं करणीयमस्ति। यतो स्थैर्यते इति लिखितं वर्तते, पूर्यते इति लिखितं वर्तते। तत्र किं भवति? द्वित्वादिकार्यं पुनः भवति वा न वा भवति इत्तावत् विचारणीयं दृश्यते। अत्र एतस्मिन् विषये अत्र किं भवति इति तावत् विचार्यते।
अत्र एवं वर्तते यद्वयोः अपि स्थितिः या वर्तते यगन्तस्य द्वित्वेन तस्य अपरनिमित्तकेन अन्तरङ्गत्वात् इति कथनं यद् वर्तते तेन अत्र यदा अतएव अत्र इत्थम् अत्र विचारितं भवति यत् यत् कथनं वर्तते अत्र तत्र एवम् अस्ति यतोहि अत्र अनन्तरं द्वितीयकार्यं भवति द्वितीयकार्ये सति आते स्तीर्यते आपो पूर्यते इति भवति आङ् पूर्वकः स्त्री धातु वर्तते पुनः शृण्वन्तु आङ् पूर्वक स्त्री धातु आङ् पूर्वक प्री इति धातु अत्र यङ् भवति आ स्त्री या आ प्रिया इत्यवस्था वर्तते अत्र यङ्गिचै सूत्रेण अत्र संज्ञगो इति सूत्रेण अत्र द्वित्वस्य प्राप्तिः अथ च ऋत इत् धातुः इत्यनेन स्त्री इत्यत्र इत्वस्य उदोष्ठपूर्वस्य इत्यनेन उत्वस्य प्राप्तिर्भवति किं वा भवेत् नित्यत्वात् दुर्वचनस्य प्राप्तिर्भवति अन्तरङ्गत्वात् अत्र इत्वम् इत्वं प्रवर्तते अनन्तरं द्वितीये कृते सति आते स्तीर्यते आपो पूर्यते इति रूपं जायते एवं तत्र सम्यक् विचारः वर्तते अस्तु तावत् अग्रे विचारः वर्तते अल्लोपस्य चेत्तोत्वयश्च नास्ति सम्प्रधारणा स्वरे नास्ति विशेषः अत्र स्तैरणी पौर्तिः इति विषये चिन्तनमस्ति भाष्यकारस्य अत्र अल्लोपो वा स्यात् अल्लोपे अत्र अल्लोपस्य च इत्तो उत्वयोः नास्ति सम्प्रधारणा स्तैरणी इत्यत्र अल्लोपस्य अल्लोपः तत्र यत्र कुत्रापि भवति अल्लोपः तस्य विषये कथनं वर्तते एवं इत्तो उत्वयश्च नास्ति सम्प्रधारणा अर्थात् स्तैरणी इत्यत्र अत्र यदि पूर्वं स्वरः स्यात् अनन्तरम् इत्त्वं स्यात् तथापि अन्तरतत्त्वम् उदात्तत्वं भवति अतः स्वरे विशेषः नास्ति फलतः स्तैरणी पौर्तिः इत्यत्र न कश्चन दोषः इति उदाहरणविषये अत्र भाष्यकारः कथितवान् अग्रे तत्र विचारः भवति प्रयोजनविषये इणिङिषि नामाद्गुणः सवर्णदीर्घत्वात् तो इणिङिषि नाम तो इण ङीषीणाम् आद्गुणः सवर्णदीर्घत्वात् प्रयोजनम् अत्र इत्थमुच्यते इण ङीषीणाम् आद्गुणः सवर्णदीर्घत्वात् प्रयोजनम् इति प्रयोजनं कुत्र वर्तते अयजो इन्द्रम् अवप इन्द्रम् वृक्ष इन्द्रम् प्लक्ष इन्द्रम् त इन्द्रम् य इन्द्रम् इति अत्र स्वरूपं वर्तते अत्र किमस्ति अयज इन्द्रम् अवप इन्द्रम् वृक्ष इन्द्रम् प्लक्ष इन्द्रम् त इन्द्रम् य इन्द्रम् इति शब्दाः सन्ति अत्र आद्गुणः इत्यस्यापि प्राप्तिर्वर्तते यतोहि अयज इन्द्रम् इति वर्तते अवप इन्द्रम् इति वर्तते तो अत्र आद्गुणः इत्यस्य प्राप्तिः वर्तते तत्र अवर्णादचि परे पूर्वपरयोः गुण एकादेशः स्यात् अच् परे रहते अच् परे इत्यत्र अत्र गुणस्य प्राप्तिर्वर्तते एवं अत्र उच्यते सवर्ण दीर्घस्यापि प्राप्तिर्वर्तते सवर्ण दीर्घस्य प्राप्तिः कथमस्ति अत्र यतोहि अत्र सवर्ण दीर्घस्य तादृशी स्थितिः नास्ति अत्र कथम सवर्ण दीर्घस्य प्राप्ति विषये अत्र उक्तं वर्तते यतोहि अयज इन्द्र इत्यत्र सवर्ण दीर्घस्य प्राप्तिर् अत्र न दृश्यते कथम अत्र सवर्ण दीर्घ विषये चिन्तनमस्ति
प्रत्ययात् सवर्णदीर्घत्वं स्यात् आद्गुणः इति भवति अन्तरङ्गतः। अत्र सवर्णदीर्घस्य कथनं कथं वर्तते इत्यस्मिन् विषये उच्यते। अत्र य इंद्र इत्यत्र यदा संप्रसारणं स्यात् तदा सवर्णदीर्घस्य आपत्ति भवितुमर्हति। यतोहि अन्यथा तत्र सवर्णदीर्घस्य अत्र स्थितिर्नास्ति। अथवा एवं वक्तुं शक्यते इण् इङ् शीनाम् अत्र य इत्यत्र एवं अस्ति वृक्ष इंद्र प्लक्ष इंद्र त इंद्र य इंद्र अवप इंद्रम। अत्र सवर्णदीर्घ विषये यत् कथनं वर्तते अनन्तरम् एतस्मिन् विषये वदिष्यामि। तो सवर्णदीर्घस्य प्राप्तिः तथा न दृश्यते, किन्तु आद्गुणः इति इत्यस्य प्राप्तिः दृश्यते। एतस्मिन् विषये पश्चात् तत्र विचार वदिष्यामि। अतएव अत्र अयं विषयः अत्रैव त्यज्यते। अग्रे तस्मिन् विषये विचारं करिष्यामि। अग्रे वार्तिककारस्य वार्तिकं वर्तते नवा सवर्णदीर्घस्य अनवकाशत्वात्। नवा एतत् अन्तरङ्गेणापि सिद्ध्यति। किं कारणं? सवर्णदीर्घत्वस्य अनवकाशत्वात्। अनवकाशः सवर्णदीर्घत्वम् आद्गुणं बाधयति। अत्र सवर्णदीर्घ विषये अत्र उच्यते यत् अत्र तु नास्ति, किन्तु दण्ड अग्रम कुमारी ईहते इत्यत्र एतस्मिन् विषये सवर्णदीर्घस्य अवकाशविषये चिन्तनमस्ति। अत्र कथयति नवा एतत् अन्तरङ्गेणापि सिद्ध्यति। किं कारणं? सवर्णदीर्घस्य अनवकाशत्वात्। अनवकाशं सवर्णदीर्घत्वम् आद्गुणं बाधयेत। एतस्मिन् विषये चिन्तनं। यथा दण्ड अग्रम इत्यत्रापि दण्ड अग्रम इत्यत्र दण्ड अग्रम अत्र गुणस् तत्र सवर्ण तत्र एवमस्ति तत्र अवर्णात् अचिपरि। तो अत्र अवर्णात् अचिपरि अत्र अग्रम इत्यस्य अकारः वर्तते, गुणस्य प्राप्तिर्भवति। एवं कुमारी अत्र ईहते इत्यत्र यणः प्राप्तिर्भवति। तो यणं गुणं च प्रबाध्य अत्र सवर्णदीर्घः प्रवर्तते इति तात्पर्यमस्ति। तो नवा एतदनुगुणापि सिद्ध्यति। किं कारणं? सवर्णदीर्घस्य अनवकाशत्वात्। सवर्णदीर्घः यदा दण्ड अग्रम इत्यत्र आद्गुणः इत्यनेन तत्र कार्यं भवितुमर्हति। एवं कुमारी ईहते इत्यत्र युकोयणीति इत्यत्र यणिसति कार्यं भवितुमर्हति। फलतः सवर्णदीर्घः अनवकाशः सन् अनवकाशो विधिरपबाधः भवति। अबाधत्वात् प्रबाध्य अत्र गुणं प्रबाध्य वृद्धिं प्रबाध्य यणं प्रबाध्य अत्र सवर्ण दीर्घः भविष्यति इति कथनं वर्तते। नवा सवर्ण दीर्घस्य दीर्घत्वस्य अनवकाशत्वात्। अतः अनवकाशत्वात् सवर्ण दीर्घः पूर्वं भविष्यति, आद्गुणः अत्र न भविष्यति इति कथनस्य आशयः। एवं रूपेण अत्र प्रतिपादितं वर्तते। तत्र णीगीशानाम् आद्गुणः सवर्ण दीर्घत्वात् इत्यस्य प्रतिपादनं कृतमस्ति इति सर्वं पुनः श्वः एतस्मिन् विषये विचारः भविष्यति। अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।